संगमग्राममाधवः AD दशमशतकात् पश्चात् उत्तरभारतात् गणितशास्त्रे योगादानानि अत्यल्पानि अभवन्। तथा केरलीयगणितशास्त्रज्ञाः योगादानेन गणितमण्डलं पुनरपि सुवर्णाभया प्रचोदितम्। केरलीयगणितशास्त्रेषु अन्यतमः प्रसिद्धः आसीत् संगमग्राममाधवः, यः केरल स्कूल ऑफ मैथमेटिक्स इति पाश्चात्यैः अभिधीयते। इरिञ्जालक्कुड रैल निस्थानकात् अर्ध किलोमीटर पश्चिमे भवति माधवाचार्यस्य इरिङाडप्पळ्ळि गेहम्। विश्वस्य विविधेभ्यः भागेभ्यः अनेके गणित ज्योतिषशास्त्र पंडिताः अत्र समागताः सन्ति। अद्यापि देशविदेशेभ्यः शास्त्रपण्डिताः संगमग्राममाधवस्य योगादानमन्विष्य अत्र समागच्छन्तः सन्ति इति आश्चर्यजनकं कार्यं वर्तते। आर्टिफिशियल इंटेलिजेंस, डेटा साइंस, क्वांटम कंप्यूटिंग, जीनोम एडिटिंग, रोबोटिंग, चैट जीपीटी इत्येतेषु अपि संगमग्राममाधवस्य सिद्धान्ताः एव अधिकतया उपयुज्यन्ते। निर्मितबुद्धिः, चैट जीपीटी इत्येतयोः आधाराः संगमग्राममाधवस्य गणितसिद्धान्ताः। निर्मितबुद्धेः आधारघटकः आर्टिफिशियल न्यूरल नेटवर्क भवति, तस्य गणितरूपं भवति काल्कुलस्। अस्मिन् रङ्गे अधिकतया उपयुज्यमानाः सिद्धान्ताः संगमग्राममाधवस्य सिद्धान्ताः भवन्ति। अयं संगमग्राममाधवः चतुर्दशशतके इरिञ्जालक्कुड जनपदस्य कल्लेट्टुङ्कर प्रदेशे जीवन महानुभावः आसीत्। गणितशास्त्रस्य अतिविशिष्टसिद्धान्तः पै सिद्धान्तः, काल्कुलस्, इन्फिनिटिव् सीरीस् इत्याद्याः अपि संगमग्राममाधवेन आविष्कृताः। अमेरिका, ब्रिटन्, जपान् इत्यादि राष्ट्रेषु साम्प्रतिके अस्मिन् काले सर्वकलाशालासु माधवाचार्यस्य सिद्धान्ताः पाठ्यविषयत्वेन पाठ्यन्ते। यद्यपि संगमग्राममाधवेन अनेके ग्रन्थाः रचिताः, तथापि शिष्याणां रचनाद्वारैव माधवाचार्यस्य आविष्कारान् अधिकृत्य लोकैः विस्तृतम् अभवत्। अपरिमित श्रेणीद्वारा समवृत्तस्य परिधिः गणयितुं योग्यं सूत्रं माधवाचार्याः आविष्कृतम्। जीवे परस्परन्यायं, त्रिकोणमिति, ज्यामिति, काल्कुलस्, कटपयादि संप्रदाय सूचिकाः इत्येतेषाम् उपज्ञाता भवति माधवाचार्यः। संगमग्राममाधवस्य प्रसिद्धः कृतिः भवति वेण्वारोहम्। तत्र एवं श्लोकाः दृश्यन्ते। बकुलाधिष्ठितत्वेन विहारो यो विशिष्यते, गृहनामनि सोऽयं स्वान्नि जनामति माधव। अनेन श्लोकेन अस्य नाम जन्मगृहम् इत्यादि अवगम्यते। बहुलं नाम इरञ्ञि इत्यर्थः। विहारम् इत्यस्य चर्च् इत्यर्थः। बहुलाधिष्ठितत्वेन विहारः इत्यस्य इरञ्ञीनिन्नपल्लि इति जन्मगृहनाम्ना लभते। माधवः इति नाम च लभते। माधवाचार्यस्य उपासनामूर्तेः मन्दिरं तेनाचार्येण वाननिरीक्षणायाः रचनायै च उपयुक्तः
शिलापीडश्च अद्यापि तत्र द्रष्टुं शक्यते। संगम ग्राममाधवाचार्यस्य कालः क्रिस्तोः पश्चात् 50-300-सहस्रतः 25-1400 पर्यन्तम् इति मन्यन्ते। कठ्मयादि सम्प्रदायेन 5म शतके वररुचि महाशयेन आविष्कृताः अक्षरसङ्ख्यां सम्प्रदायाः भवति। अस्मिन् सम्प्रदाये प्रत्येकम् अक्षरस्य मूल्यं कल्प्यते। स्वरस्य संख्या शून्यमेव। व्यञ्जनाक्षराणाम् अक्षरमूल्यं वर्तते। संख्यानाम् अनन्तता वर्तते इति सिद्धान्तः प्रथमतया माधवाचार्येणैव रूपीकृतम् इति पाश्चात्य शास्त्रज्ञैरपि अङ्गीकृतम् अस्ति। सैन्, कोसैन् इत्यादि त्रिकोणमिति सिद्धान्तानाम् उपज्ञाता अपि अयं महाशय एव अपि उपलभ्यते। संगमग्राम माधवाचार्यस्य हृदयः इति कथ्यमानाः गोलवाधं, मध्यमतयन, मध्यमप्रकरण इत्यादि ग्रन्थाः टेक्सास्, न्यू आण्ड्रूस्, माञ्चेस्टर् सर्वकलाशालासु उपलभ्यते।